येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं कुत्र वयं स्मः? चातुर्थिकप्रकरणम्। रक्ताद्यर्थकप्रकरणं न? आम्। तत्र अग्रिमं प्रकरणम् अथ तद्धिते चातुरर्थिकप्रकरणम् इति नाम अस्ति। चातुरर्थिकप्रकरणम् इति एकः गणः, एकः ग्रूप् अस्ति। तत्र भिन्नभिन्नविषयाः आगच्छन्ति। तत्र चातुरर्थिकप्रकरणम् इत्येव एकः गणः अस्ति। अग्रे एकः विभागः अस्ति, प्रकरणमस्ति। इदानीम् एतस्य प्रकरणस्य नाम अस्ति रक्ताद्यर्थकप्रकरणम्। रक्ताद्यर्थकप्रकरणं, रक्तादि तेन रक्तं रागात् इति सूत्रेण आरम्भः अत्र। तर्हि रक्तम् इत्यर्थे रज्यते अनेन इति रक्तं, रज्यते अनेन इति रागः इति। आरक्तम् इत्यादि कलरिङ्ग् इत्यर्थे रक्तम् इति शब्दस्य प्रयोगः। वर्णलेपनम् इत्यर्थः रक्तमिति। शरीरे रक्तं यदस्ति तेन सह एतस्य कोऽपि सम्बन्धः नास्ति। तर्हि अत्र तर्हि तत्र इदानीं पर्यन्तं प्रकरणे किम् आसीत्? अपत्याधिकारप्रकरणम् आसीत्। तर्हि इदानीं तद् स विषयः इदानीम् अत्र किञ्चित् समाप्तः। यद् अपत्यार्थे विहितप्रत्ययानां तदनन्तरं पुनः तस्य विवरणं समाप्तं, तस्य निर्वचनं कृत्वा इदानीं सामान्यलोकोपयोगी शब्दानां विषये आचार्यः सूत्राणि प्रतिपादयति। सामान्यशब्दाः, सामान्यलोकोपयोगी शब्दाः, तत्र भिन्नभिन्न अर्थेषु प्रयोगाः भवन्ति। तर्हि तस्मिन् विषये पुनः इदानीम् अत्र आरम्भः भवति। रागः इति अस्ति। तत्र रज्यते अनेन इति रागः इत्युक्ते एकवस्तु अपरं वर्णं करोति इति, वर्णपरिवर्तनं, तदेव रागः इति। तर्हि तत्र तादृशशब्दानां विषये इदानीं रङ्गविशेषशब्दानां ततः आरम्भं करोति। अन्यान्यविषयाः अपि सन्ति, केवलं रङ्गविषयः इति नास्ति, अन्येपि सन्ति। तेन कारणेन एतद् आरम्भः एवमस्ति इति कृत्वा तेन रक्तं रागादिति सूत्रेण रक्तविषयकं रागविषयकम् अस्ति इति कृत्वा रक्तादि इति रक्तादि अर्थप्रकरणम् इति तस्य नाम दत्तमस्ति। तावदेव, अन्यत् तत्र किमपि नास्ति। तर्हि वयम् आरम्भं कुर्मः। तत्र प्रथमं सूत्रमस्ति तेन रक्तं रागात् इति प्रथमं सूत्रं। तेन रक्तं रागात्। तेन रक्तं रागात् इति सूत्रं, त्रिपदं सूत्रं। तेन रक्तं रागात् इति त्रिपदं सूत्रम्। समर्थानां प्रथमाद्वा इत्यादि तत्र एतत् सर्वं भवति, अर्थात् अनुवृत्ति भवति। समर्थानां प्रथमाद्वा इति अधिकारः, तद्धिताः इति अधिकारः, ज्ञाप्रातिपदिकादिति, प्रत्ययः इति, परश्च इति, एतत् सर्वं एस् यूजुवल् सर्वत्र चलति, तद् अत्रापि चलति। अर्थात् समर्थानां प्रथमाद्वा
अनन्तरम् एतत् सर्वं तत्रापि चलति। तर्हि एतत् सर्वम् अन्यविशेषतया अधिकारसूत्राणि एव अत्र सन्ति। अत्र तु विशेषतया अनुवृत्ति इति तथा नास्ति। अधिकारसूत्राणां तत्र उल्लेखः अस्ति तावत्। तर्हि तेन रक्तं रागादिति तत्र रागशब्दस्य विवरणं करोति आचार्यः। रज्यते अनेन इति रागः। रज्यते रज्यते इत्युक्ते वर्णान्तरं प्राप्यते अनेन इति अर्थः। पश्यतु, रज्यते रज्यते इत्यस्य वर्णान्तरं प्राप्यते अनेन इत्यर्थे रञ्जेः रञ्जधातु रञ्जेः करणे करणार्थे खञ् प्रत्यये कृते खञ्च भावकरणयोः इति यलोपे किं भवति? चचोः खुगिण्यतोः इति कुत्वे रागशब्दः इति वदति। खञ् रञ्जधातुतः खञ् प्रत्ययः वृद्धि भवति आदि राञ्ज भवति खनिज भावकरणयोः इति तत्र रज्यते इति तत्र पुनः यलोपे चचोः कुखिण्यतेः इति एतत् सर्वं वयं कृत्प्रकरणे पठामः। एतादृशशब्दाः तत्र भवन्ति। तेन अहम् अत्र अधिकं विवरणं न करोमि अस्मिन् विषये। केवलं तस्य विवरणम् अर्थविवरणं कर्तुम् अहम् अत्र आगतवान्। तथा च रागशब्देन रञ्जनसाधनं द्रव्यमुक्तं भवति इति। रागशब्देन कः तेन वदति खलु नखरागः नखरागः इति प्रयोगः। नखरागः इत्युक्ते यद् भवन्तः क्यूटेक्स् इति वदन्ति तद् नखरागः। ओष्ठरागः इति एतद् तादृशवर्णाः किं भवन्ति लिप्स्टिक् इत्यादिकं वदन्ति। मुखरागः इति वदति। पौडर् टाकं पौडर्स् यदा भिन्नभिन्नवर्णाः भवति किञ्चित् सर्वं मुखरागः इत्युच्यते। तर्हि एतत् सर्वं कलर् करोति। तेन रागशब्देन रञ्जनसाधनं द्रव्यम् इत्यर्थः। रञ्जनसाधनम् इत्युक्ते रज्यते वर्णान्तरं प्राप्यते इत्यर्थः। तर्हि रागशब्दस्य अत्र अर्थः रञ्जनसाधनं द्रव्यम् उक्तं भवति। तेन इति अत्र सामान्यनिर्देशः। तेन रक्तं रागादिति। तेन इत्यस्य सामान्यनिर्देशः तेन इति। तथा च तेन रक्तवर्णान्तरं प्राप्तम् इत्यर्थे तेन रक्तं वर्णान्तरं तेन रक्तम् इत्युक्ते वर्णान्तरं प्राप्तम् इति। रक्तम् इति शब्दस्य कः अर्थः अत्र? वर्णान्तरं प्राप्तम् इति। तेन रागेण रक्तं वर्णान्तरं प्राप्तम् इत्यर्थे रागात् रञ्जनद्रव्यवाचकात् तृतीयान्तात् अन् इत्यर्थः। सूत्रार्थः एवं भवति। तेन रक्तं रागादिति अस्ति खलु सूत्रं। सूत्रस्य विवरणं किमपि तत्र नास्ति। तत्र सूत्रार्थः तत्र न दत्तः। केवलं रज्यते अनेन इति रागः इत्येव उक्तम्। सूत्रार्थः तु अस्माभिः कुतः स्वीकरणीयः? कुतः स्वीकरणीयः? मनोरमातः वयं पश्यामः। तेन च तेन एतदस्ति सूत्र एषः अस्ति सूत्रार्थः। तेन रक्तम् इत्युक्ते वर्णान्तरप्राप्तं। तेन रक्तं रागादिति अस्ति खलु। तेन इति सामान्यनिर्देशः। तेन रक्तं वर्णान्तरप्राप्तम् इति रक्तम् इत्यस्य अर्थः। इत्यर्थे रागाद् इत्युक्ते रञ्जनद्रव्यवाचकात्। रागाद् इत्युक्ते रञ्जनद्रव्यवाचकात् अर्थात् येन रञ्जनं भवति तद्द्रव्यं। रञ्जनद्रव्यवाचकात् तृतीयान्तात् अण् स्यात् इत्यर्थः। अण् इत्यत्र एवम् अर्थमस्ति प्राग्दीव्यतो अण् इति अधिकारे भवति एतत्।
तेन कारणेन अत्र अण् प्रत्ययः भवति, अण्कामन्, अण् सामान्यप्रत्ययः, अण् इति सामान्यप्रत्ययः, अण् प्रत्ययः भवति, अण् प्रत्ययः अत्र भवति। तर्हि पश्यतु, सूत्रार्थः तु स्पष्टः विवृतः। किं किम् अस्ति? रक्तेन रक्तं वर्णान्तरं प्राप्तं, वर्णान्तरं प्राप्तम् इत्यर्थे रागात्, रागात् इत्युक्ते रञ्जनद्रव्यवाचकात् तृतीयान्तात् अण् इति। तर्हि वयम् इदानीं तत्र अग्रे गच्छामः। तत्र उदाहरणमस्ति, कषायेण रक्तं वस्त्रं काषायम्, कषायेण रक्तं वस्त्रं काषायम् इति अस्ति। कषायेण रक्तं वस्त्रम् इत्युक्ते कषायो नाम धातुविशेषः, कषायः धातुविशेषः, गैरिकवर्णः। कषायवर्णः इति यदा भवन्तः जानन्ति खलु, यदा यदा सन्न्यासिनः एते सर्वे धरन्ति ते वस्तुतः काषायवस्त्रम् इत्यर्थः। तर्हि कषायो नाम द्रव्यविशेषः, तदेकः धातुविशेषः। तेन धातुविशेषः रञ्जनद्रव्यं, तद् रञ्जनद्रव्यम् अस्ति। तर्हि तेन रञ्जनद्रव्येण वर्णान्तरं प्राप्तम् इत्यर्थे काषाय इति शब्दः। तर्हि रञ्जनद्रव्यवाचकः अस्ति कषाय, तेन रक्तं वर्णान्तरं प्राप्तं काषायम् इत्यर्थः। अर्थात् कषायेण धातुविशेषेण रञ्जनद्रव्येण रक्तम् इत्युक्ते वर्णान्तरं प्राप्तं काषायम् इति शब्दस्य अर्थः। कषायेण रक्तं वस्त्रं काषायम् इति अस्ति। तर्हि कथमस्ति प्रक्रिया? कषायेण रक्तं वस्त्रमिति कषायशब्दः, कषायशब्दात् किं भवति? कषायशब्दात् अण् प्रत्ययः, अनेन सूत्रेण कषाय अण्, कषाय अण्, कषाय अण् इति स्थिते कषाय गैरिकवर्णः, कषायवर्णस्य अपरनाम अस्ति गैरिकवर्णः इति, गैरिकवर्णः। गिरेः इदमिति गैरिक, पहाडी, कारणं तत्र तादृशवर्णः भवति खलु, तत्र ते पत्थर्। तर्हि तत्र कषायशब्दः, कषायशब्दात् अण् प्रत्ययः अनेन सूत्रेण तेन कषायेण रक्तं वस्त्रं कषाय वस्तुतः एकवारं वदामि केवलं स्मारणाय। कषायेण इति अस्ति मूलशब्दः, तत्र सुपोतादिप्रातिपदिकयोः इति सूत्रेण तत्र किं भवति? ट इत्यस्य लोपः भवति, तेन कषाय इति तत्र तिष्ठति। तद् वारं वारम् अहं वदामि, सर्वदा भवता ज्ञातव्यं तत्। कषायेण रक्तं वस्त्रम् इति, कषायेण इति तृतीयं शब्दः अण् भवति, परन्तु यदा अण् भवति तदा किं भवति? ट इत्यस्य लोपः भवति, ट इत्यस्य सुपो धातु प्रातिपदिकयोः इति लोपः भवति। तर्हि कषाय इति भवति, कषाय, कषाय, कषाय शब्दात् आदिवृद्धि, आशाय, आदिवृद्धि, आदिवृद्धौ किं भवति पुनः? तत्र यस्य दिज इति अकारलोपः, तर्हि काषाय अ काषाय, काषाय सुप्रत्ययादेशे पूर्वरूपे काषायम् इति नपुंसकलिङ्गशब्दः। वस्त्रमस्ति खलु, वस्त्रस्य विशेषणमस्ति, काषायं वस्त्रम् इति तस्य विशेषणमस्ति। तस्य विशेषणमस्ति इति कृत्वा तत्र किं नास्ति? तत्र नपुंसकलिङ्गमस्ति, काषायं वस्त्रम्। एवम् अपरः शब्दः अस्ति किं? माञ्जिष्ठम् इति, माञ्जिष्ठम् इति शब्दः। मञ्जिष्ठं नाम रञ्जनद्रव्यविशेषः। मञ्जिष्ठ इति मम स्मरणानुसारम् अहं न जानामि। मञ्जिष्ठ इति किं भवति? तद् किं वदति? तद् भवन्तः कुर्वन्ति खलु, किं
नखेषु स्थापयति एक किं वदति अस्य शिरसि सर्वं स्थापयति किं वदति नेल पेंट हे कश्चन पत्रमस्ति खलु किं तद् एवं पेषणं कृत्वा नखे स्थापयति तर्हि रक्तवर्णः भवति तद् जनाः शिरसि अपि स्थापयति किं नाम तस्य हिंदी भाषायां मेहंदी मेहंदी राइट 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 मेहंदी तदस्ति मंजिष्ठा इति मंजिष्ठा इति मम मम एवं धारणा अस्ति एकवारम् अमरकोशं पश्यतु एकवारम् अहं न जानामि मम एवं स्मृतम् इति स्मरणे अस्ति मंजिष्ठा इति मेहंदी अस्ति इति मंजिष्ठा इति वदति तस्य तर्हि तेन रक्तम् इति मंजिष्ठं नाम रञ्जनद्रव्यविशेषः मंजिष्ठं नाम रञ्जनद्रव्यविशेषः तस्मात् रक्तं मंजिष्ठेन रक्तम् इत्यर्थे माञ्जिष्ठम् इति प्रयोगः मंजिष्ठेन रक्तम् इत्यर्थे माञ्जिष्ठम् इति प्रयोगः मंजिष्ठशब्दः मंजिष्ठशब्दात् अण् प्रत्ययः मंजिष्ठशब्दात् अण् प्रत्ययः कथं भवति रूपं रञ्जनद्रव्य मंजिष्ठेन रक्तम् इति अर्थे माञ्जिष्ठम् तर्हि कथं भवति अग्रे माञ्जिष्ठं माञ्जिष्ठ अण् मंजिष्ठा अण् भवति अनन्तरं आदिवृद्धिः भवति तदनन्तरं किं भवति अग्रे माञ्जिष्ठं सुप्रत्यये अमादेशपूर्वं माञ्जिष्ठम् अग्रिमं तर्हि एतद् रागाद् किम् इति अत्र अर्थात् रागादित्युक्ते कः अर्थः उक्तः रागादित्युक्ते कः अर्थः रञ्जनद्रव्येण रक्तं भवति चेदेव एवं भवति केनापि व्यक्तिना करोति तन्न भवति यदा देवदत्तेन रक्तं वस्त्रं देवदत्तेन वर्णान्तरं कृतवान् देवदत्तः रञ्जनद्रव्यं नास्ति देवदत्तः तत्र रञ्जनद्रव्यं नास्ति तेन कारणेन तत्र किमस्ति दैवदत्तम् इति न भवति पश्यतु तदर्थं रागादिति किमर्थं रागादित्युक्ते रञ्जनद्रव्येण यत् वर्णान्तरं प्राप्नोति तत्रैव रञ्जनद्रव्यवाचकात् किं भवति इत्युक्तम् अण् प्रत्ययः भवति रञ्जनद्रव्यवाचकादेव अण् प्रत्ययः भवति यः करोति स्वयं तु वर्णपरिवर्तनं न भवति येन केनापि तत् करणीयं भवति सत्यं न यदा रागः इति रक्तम् इति केनापि करणीयं भवति वर्णान्तरप्राप्तिः तर्हि देवदत्तेन क्रियते तत् कार्यं परन्तु तर्हि देवदत्तशब्दात् किं न भवति अण् प्रत्ययः न भवति कारणं किमर्थं देवदत्तः तत्र नास्ति देवदत्तः रञ्जनद्रव्यवाचकं नास्ति तेन कारणेन देवदत्तः न भवेत् इति कृत्वा आचार्यः सूत्रे किम् उक्तवान् रागादिति उक्तवान् रागादिति प्रयोगः आचार्येण तेन कृतः तेन रागादिति रञ्जनद्रव्येण रागादित्यस्य रञ्जनद्रव्यवाचकादेव भवति। यः करोति तस्मात् न भवति
सो क्लियर् अस्ति रागादिति शब्देन किं भवति यदा अन्यत्र विहाय रञ्जनद्रव्यवाचकं विहाय अन्यत्र अस्य सूत्रस्य प्रवृत्तिः न भवति इति दर्शयितुं तत्र व्यावृत्तिनिमित्तं सूत्रे किं रागात् इति शब्दः रागात् इति शब्दः तेन किं भवति देवदत्तेन रक्तं वस्त्रम् इत्यत्र किं नास्ति देवदत्तेन रक्तं वस्त्रम् इत्यत्र किं नास्ति तत्र किं प्रत्ययः नास्ति तस्मात् शब्दः प्रत्ययः दैवदत्तम् इति प्रयोगः न भवति दैवदत्तम् इति प्रयोगः न भवति इति तावदेव अस्ति तस्मिन् विषये वक्तव्यम् अग्रे गच्छामः वयं अग्रिमं सूत्रमस्ति लाक्षारोचनाढक् इति सूत्रम् लाक्षारोचनाढक् लाक्षारोचनाढक् किमस्ति अत्र पश्यामः अणः अपवादः पूर्वोक्त सर्वविषयाः अत्रापि भवन्ति तेन रक्तं रागात् इति अत्रापि अनुवर्तते तेन रक्तं रागात् इति अत्रापि अनुवर्तते तथ्याः ज्ञापुप्रातिपदिकात् प्रत्ययः परश्च इति अधिकारः तत्सिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति अत्र अधिकारः तर्हि सूत्रार्थं भवति अत्र शब्दद्वयं दत्तमस्ति किं किमस्ति तत्र लाक्षा इति शब्दः रोचना इति शब्दः लाक्षारोचनात् ढक् लाक्षारोचनात् ढक् इति द्विपदं सूत्रम् लाक्षारोचनात् ढक् इति द्विपदं सूत्रमस्ति तर्हि तत्र शब्दद्वयं लाक्षा इति शब्दः अपरः शब्दः अस्ति रोचना इति शब्दः एताभ्यां शब्दाभ्यां किं भवति तेन रक्तं रागात् इत्यर्थे अण् प्रत्ययः ठक् प्रत्ययः भवति इत्यर्थः अणः अपवादः एषः अणो अपवादः इत्युक्ते पूर्वसूत्रेण प्रतिपादितमस्ति तत्र प्राग्दीप्यतो अण् इति वयं कृतवन्तः तत्र तस्य अपवादः अस्ति अत्र किं ठक् प्रत्ययः सूत्रतः स्पष्टः इति कृत्वा सूत्रार्थः तु न दत्तः तथापि एवमस्ति तृतीयान्तेन समर्थेन पुनः रागविशेषवाची लाक्षा तथा रोचना इति प्रातिपदिकेभ्यः रक्तम् इत्यर्थे ठक् प्रत्ययः भवति इत्यर्थः वर्णान्तरं प्राप्तमित्यर्थे ठक् प्रत्ययः भवति अत्र रञ्जनद्रव्यवाचकमस्ति किं लाक्षा अस्ति रोचकम् अस्ति लाक्षा भवन्तः जानन्ति लाक्षा इति लाक्षा किं वदति तस्य ला किं वदति लाक् लाक्षा लाक्षागृहमिति महाभारते अस्ति खलु लाक्षागृहं लाक्षेण निर्मितं गृहम् इति लाक्षा इति स्त्रीलिङ्गशब्दः लाक्षया रक्त इति तत्र लाक्षिकम् इति अस्ति लाक्षया रक्तं वस्त्रम् लाक्षया रक्तं वस्त्रम् पटः इति शेषः इति लाक्षिकः
पट इति अस्ति। लाक्षिकः पटः। लाक्षिकः पटः इति। तत्र कथं भवति विग्रहवाक्यं? लाक्षया रक्तः पटः इत्यर्थे लाक्षशब्दात् ठक् प्रत्ययः। लाक्षशब्दात् ठक् प्रत्ययः। लाक् से रंगा हुआ इत्यर्थः। लाखः तर्हि लाक्षशब्दः लाक्षा इति अस्ति। लाक्षा इत्यस्ति ककारः भवति। ठ प्रत्ययस्य किं भवति? इक आदेशः। तस्य इकः इति। तस्य इकः इति सूत्रेण ठ प्रत्ययस्य स्थाने इक आदेशः। तर्हि लाक्ष इक यस्यति च इति अकारलोपः। लाक्ष इक लाक्षिक। लाक्षिक इति भवति। लाक्षिक। अग्रिमं किमस्ति? अग्रिमशब्दः कः? रौचनिकम् इति शब्दः। रौचनिकं। रोचन इत्युक्ते गोरोचनं। गोरोचनम् इति सुगन्धद्रव्यः अस्ति। गोरोचनम् इति रोचनं। गोरोचनेन रक्तं। गोरोचनेन रक्तं। गोरोचनेन रक्तम् इत्यर्थे गोरोचनेन रक्तम् इत्यर्थे किं भवति? तर्हि एवं भवति। रोचनया रक्तः पटः। पटः इति वक्तव्यमस्ति। गोरोचनमिति तदर्थः। शब्दः रोचनमिति। रोचनया रक्तः पटः। रोचनया रक्तः पटः। रोचनया रक्तः पटः। रोचना इति शब्दः। रोचना शब्दात् किं भवति? ठक् प्रत्ययः। ठक् प्रत्ययस्य ककारस्य सप्तलोपः। रोचना ठ। ठस्य कः इति इकादेशः। तर्हि रोचना इक आदिवृद्धि। रौचना इक यस्यति च इति आकारलोपः। रौचनिक रौचनिक। सिम्रन् भवती किं वदति? भवती म्यूट् अस्ति। न तदेव उक्तवती। अस्तु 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 अस्तु। अहं चिन्तितवान् किमपि वदति इति। अस्तु गुड्। तर्हि अग्रे गच्छामः वयं। तर्हि रौचनिकः इति तत्र शब्दः अस्ति। इदानीं तेन सह अस्मिन्नेव सूत्रे अन्तर्गतं वार्तिकं शक्ककर्दमाभ्याम् उपसङ्ख्यानम् इति। शक्ल इति शब्दात् पुनः किमस्ति? कर्दमशब्दादपि तेन रक्तम् इत्यर्थे ठक् प्रत्ययः भवेत् इति अर्थः। किमस्ति? के शब्दाः? शकल इति शब्दः। तदनन्तरं पुनः किं? शकलशब्दः कर्दमशब्दः। अन्ये वार्तिकानि सन्ति। चत्वारि वार्तिकानि सन्ति तत्र। अस्मिन् विषये चत्वारि वार्तिकानि सन्ति। पश्यामः एकैकम्। शाकलिकः इति भवति। अर्थात् तत्र शाकलिकः शकलो नाम रागद्रव्यविशेषः। शकलो नाम किमपि ब्लैक् कलर्
शकलवर्णस्य अर्थः ब्लाक् शकलवर्णः ब्लाक् कलर् किमपि अस्ति शकल तर्हि शकलेन रक्तः पटः शकलेन रक्तः पटः वार्तिकस्य अर्थः स्पष्टः पूर्वं यदा शब्दद्वयम् उक्तं तेन सह एतत् शब्दद्वयमपि योजनीयम् इति वार्तिककारस्य मतं तत्र शकलशब्दोऽपि अस्ति कर्दमशब्दोऽपि अस्ति एतयोः द्वयोः उपसंख्यानं करणीयम् उपसंख्यानं करणीयम् इत्युक्ते पूर्वोक्त प्रत्ययः रक्तं रागादित्यर्थे शकलशब्दादपि भवति कर्दमशब्दादपि भवति इत्यर्थः शकल शब्दाभ्यां रक्तार्थे रक्तम् ठक् प्रत्ययः स्यात् तर्हि शकल ठ शकल इक आदिवृत्ति शाकल इक यस्य च इत्यकारलोपः शाकल इक शाकलिक शाकलिक इति अर्थः शाकलिकः इति पुल्लिङ्गे सुप्ते ऋते विसर्गे शाकलिकः इति तत्र किमस्ति शाकलिकः इति अभवत् रैट् अपरः शब्दः अस्ति कर्दमशब्दः कर्दमेन रक्तः वस्त्रः कार्दमिकः कर्दमः इत्युक्ते पङ्कः कर्दमः इत्युक्ते पङ्कः किचन् कर्दमशब्दः प्रसिद्धः अस्ति कर्दमः पङ्कः इत्यर्थे कर्दमः इति शब्दः सो कर्दमः इति शब्दात् कार्दमिकः इति भवति कर्दमः इति शब्दात् कार्दमिकः इति भवति कर्दमशब्दः कर्दमशब्दात् अनेन वार्तिकेन किं भवति कर्दमशब्दात् अनेन वार्तिकेन ठक् प्रत्ययः कर्दम ठक् कर्दम ठक् तर्हि ठ कर्दम ठकारस्य स्थाने इकादेशः कर्दम इक आदिवृत्ति कार्दम इक ऐसे इत्यादि अकारलोपे कार्दम इक कार्दमिक कार्दमिकः पटः इत्युक्ते यद् वस्त्रं पङ्के पतितं वा अथवा पङ्केन रक्तं वा इत्यर्थे कार्दमिकः पटः कार्दमिकः पटः पश्यतु तत्र कार्दमिकः तर्हि शाकलिकः पटः शाकलिकः शकलो रागद्रव्यविशेषः इति भाष्येषु न एतद् दृष्टम् इति भाष्येषु न एतद् दृष्टं वृत्तिरिति वृत्तिरिति इत्युक्ते तत्र किमस्ति एतद् वस्तुतः आभ्याम् अनपि इति वृत्तिः इति अस्ति अर्थात् वृत्तिकारः तस्य मते तु एताभ्यां शब्दाभ्याम् अण्प्रत्ययोऽपि भवितुमर्हति इति अस्ति तदेव आचार्यः तत्र वदति वृत्तिः सूत्रं पश्यतु किम् आभ्याम् अनपि इति वृत्तिकारः हरदतः तस्य मतं किं भवति आभ्याम् इत्युक्ते शकलशब्दः कर्दमशब्दः एताभ्यां किं भवितुमर्हति अण्प्रत्ययोऽपि भवितुमर्हति अण्प्रत्ययोऽपि अस्ति इति कस्य मतं वृत्तिकारस्य मतं भाष्ये तु नास्ति भाष्ये तु नास्ति तदेव आचार्यः मनोरमायां वदति किं मनोरमाकारः भाष्ये तु नैतद्दृष्टं भाष्ये तु नैतद्दृष्टं भाष्ये अयं प्रयोगः न दृष्टः अतः प्रत्ययान्तशब्दस्य प्रयोगः भाष्ये न दृष्टः तदेव वृत्तिकारस्य मतानुसारं अण्प्रत्ययान्तरूपद्वयमपि अस्माभिः द्रष्टव्यम् तर्हि शकलशब्दात् अण्प्रत्ययः भवति चेत् शाकलः इति रूपं भवति किं भवति शाकलः
शकलशब्दः शकलशब्दात् अण् शकलशब्दात् अण् शकल अ शकल अ तर्हि अतिवृद्धि शाकल अ यस्य दिशा शाकलः शाकल सुप्रत्यये विसर्गे शाकलः इति रूपमस्ति कार्दमः इति रूपमस्ति कार्दमः कार्दमः इति कर्दमशब्दः अण् प्रत्ययः आदिवृद्धि कार्दमः इति दकारालोपः कार्दम अ कार्दमः इति रूपं भवति कार्दमः इति प्रथमं वार्तिकं तत्र द्वितीयं वार्तिकमस्ति नील्या अण् इति वार्तिकं नील्या अण् अण् प्रत्ययः शब्दः अण् इति प्रत्ययः विधीयते अण् प्रत्ययः विधीयते नील्या अण् इति नील एतदपि अणः अपवादः